तर्हि प्रश्नः एषः किमस्ति, कथं तर्हि आप्यम् इति तत्र प्रश्नः, कथं तर्हि आप्यम् इति प्रश्नः, कथं किमर्थम् अम्मयम् इति भवेत् खलु, तत्र अप् अम्मयम् इति कथं भवति रूपम् इति एकः प्रश्नः। आप्यम् इति कथं भवति रूपम् इति प्रश्नः। तर्हि तत्र तस्य उत्तरमस्ति, यदा अप् इति भवति, अप् इति भवति चेत् आप इति शब्दस्य यदा तत्र एवं भवितव्यं खलु इति अम्मयम् इति मयट् प्रत्ययः तत्र भवेत् वा इति प्रश्नः। आप्यम् इति कथं रूपं भवति इति, जलस्य विकारः अस्ति, जल अप् इति, अपः विकारः इत्यर्थे अप् इति शब्दात् मयट् प्रत्यये सति अम्मयम् इति रूपेण भाव्यं तत्र, परन्तु तथा न दृश्यते। आप्यम् इति रूपं दृश्यते, तत् कथम् इति प्रश्नः। तस्य उत्तरमस्ति, तस्य इदम् इति अनन्तात् स्वार्थे श्यन्य, तस्य रूपस्य निष्पत्ति आचार्यः भिन्नतया वदति। आप्यम् इति यः शब्दः दृश्यते तत् मयट् प्रत्ययः नास्ति, अस्मिन् अर्थेपि नास्ति। तर्हि तस्य कः अर्थः? तस्य इदम् इत्यर्थे, तस्य इदम् इत्यर्थे अनन्तः शब्दः सः। अप् अप् इति शब्दात् अण्, तर्हि आप भवति, तदनन्तरं पुनः आप इति शब्दः भवति, आप इति शब्दः भवति, तस्मात् पुनः किं भवति? स्वार्थे शन्यप्रत्ययः भवति, स्वार्थे शन्यप्रत्ययः भवति। शन्यप्रत्ययः भूत्वा तत्र किं भवति? शकारस्य संज्ञालोपः भवति, ञकारस्य संज्ञा य अवशिष्यते, तर्हि तत्र यकारे सति आप्य इति रूपं भवति। तर्हि अपः इदम् इत्यर्थे आप्यं, न तु अपः विकारः इति आचार्यः तस्य विवरणं करोति तत्र। तत्र तावदुक्त्वा वयम् अग्रे गच्छामः। तर्हि वाङ्मयम् इति रूपं सिद्धं, मयट् प्रत्ययान्तः वाङ्मयं, तदनन्तरं पुनः किं कः शब्दः? त्वङ्मयं, वाङ्मयम्, आम्रमयम् इत्यादि शब्दाः अत्र मयट् प्रत्ययान्ताः शब्दाः निष्पन्नाः। गोश्च पुरीशे इति, पुरीशमिति विसर्जनं, पुरीशमिति विसर्जनं, विसर्ज्यं यदस्ति तत् पुरीशम् इत्युच्यते। तस्मिन् अर्थे गोः पुरीशम् इति, गोः विसर्जनं किं भवति? गोः च पुरीशे इति चकारग्रहणेन मयट्, मयट् प्रत्ययः अत्र अनुवर्तते। मयट् तद्धितः ज्ञाप्रातिपदिकादिति सर्वं तत्र अनुवर्तते। गोः पुरीशं, गोः विसर्जं मलम् इत्यर्थे गोशब्दात् किं भवति? गोशब्दात् मयट् प्रत्ययः भवति। पुरीशः इत्यस्य मलमित्यर्थः। तर्हि गोः विकारः इति तत्र न भवति अर्थः, गोः विकारः इति न भवति, तत्र तस्मिन्नेव अर्थे भवति, अर्थात् गोः पुरीशम् इत्येव अर्थे भवति। कारण सः पुरीशं तु न अवयवः न तु विकारः, उभयमपि नास्ति, तेन कारणेन स्वतन्त्रम् उक्तम् आचार्येण, गोः पुरीशम् इत्येव उक्तं। गोः पुरीशं गोमयम् इति तत्र पश्यतु, यद्यपि गो नित्यं मयट् इति अनुवर्तते, गोश्च पुरीशे नित्यं मयट् इति अनुवर्तते, गोमयमिति तत्र यद्यपि पुरीशं गोः विकारः न, यद्यपि पुरीशं न गोः विकारः नाप्यवयवः, तथापि तस्य इदम् इत्यर्थे अयं प्रत्ययः, तस्य इदम् इत्यर्थे गोः इदम् इत्यर्थे अयं प्रत्ययः। वस्तुतः तद् गोमयमिति गोः विकारः इति विग्रहवाक्यं न करणीयं। गोमयमिति
गोः गोः अवयवः इत्यपि एतावत्पर्यन्तं स एव प्रक्रिया चलति खलु, तर्हि तथा न वक्तव्यम् इति। गोः इदम् इत्यर्थे गोशब्दात् मयट् प्रत्ययः, गोशब्दात् मयट्, गोमयम् इत्युक्ते गोबर्, गोबर् इत्यर्थे गोमयम् इति शब्दस्य प्रयोगः। गोः पुरुषम् इति गोमयम्, गोशब्दात् मयट् प्रत्ययः, मयट् प्रत्यये सति तत्र किं भवति, मयट् प्रत्यये सति गोमय सुप्रत्ययमादेशे पूर्वरूपे गोमयम् इति भवति, गोमयम् इति भवति। तर्हि अग्रे गच्छामः। पिष्टाद् च इति अस्ति, पिष्टाद् च, पिष्टाद् इत्युक्ते पिष्टं, पिष्टं नाम किमस्ति, पिष्टं नाम किं वदामः, यदा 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 वयं वदामः खलु सुपिष्टकम् इत्यादिकं वदामः न, पिष्टं नाम यदा यदा आटा आटा तस्य गोधूमस्य चूर्णम् इति पिष्टं भवति, यदा रोटिका निर्माणं करोति तर्हि गोधूमपिष्टकं भवति, तत्र तदुपयुज्य यदा यदा तदा तर्हि पिष्टाद् च, पिष्टमयम् इति, मयट् स्याद् विकारे, पिष्टस्य विकारः, पिष्टस्य विकारः यदा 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 आटा इति वदति खलु, तेन तेन कृतं यद् भस्म, भस्मरूपेण यदस्ति तत् पौडर्, तत् पिष्टम् इत्युच्यते। वयं बिस्कट् इत्यर्थे सुपिष्टकम् इति वदामः, बिस्कट् इत्यर्थे सुपिष्टकम् इति शब्दस्य प्रयोगः, तत्र पिष्टमस्ति खलु, तेन तेन कारणेन पिष्टस्य विकारः इत्यर्थे, तर्हि तत्र पिष्टमयम् इति, पिष्टात् च, पिष्टात् च इति, पिष्टात् च मयट् तस्य विकारः इत्यादि उदाहरणं तत्र भवति। तत्र मनोरमं पश्यामः किञ्चित्, शेषपूरणेन सूत्रं व्याजष्टे किमपि नास्ति, तत्र विशिष्य किमपि नास्ति, तर्हि मयट् स्याद् विकारे इति अवगन्तव्यम् अस्माभिः। मयट् प्रत्ययः भवति पिष्टशब्दात् मयट् प्रत्यये सति किं भवति, टकारस्य संज्ञालोपः, पिष्टमयं भस्म इत्यर्थः। कश्चन प्रश्नः, तर्हि पिष्टमयम् इति नित्यं भवति खलु, तर्हि कथं पैष्टी इति प्रयोगः कथम् आगतः इति एकः प्रश्नः। पैष्टी इत्यपि प्रयोगः अस्ति, पैष्टी। तर्हि यदा पैष्टी इत्युक्ते किमस्ति भवन्तः जानन्ति वा, पैष्टी इत्युक्ते मद्यमस्ति, सुरा, गोधूमेन निर्मिता सुरा पैष्टी इत्युच्यते। तत्र गोधूमः भवति खलु, तत्र तथा सुरा भवति, सुरा निर्माणं भवति, आटा, तदुपयुज्य मद्यनिर्माणं कुर्वन्ति, तस्य मद्यस्य नाम अस्ति पैष्टी इति, सुराविशेषः। तर्हि तद् वस्तुतः कथं भवति इत्युक्ते, तस्य तत्र किं, तत्र मय इति न भवति, मयट् प्रत्ययः न भवति। किमर्थम् इत्युक्ते तत्र अयम् अर्थः नास्ति, तेन सम्बन्धसामान्येन तस्य इदम् इति सूत्रेण तत्र अण् प्रत्ययः भवति, पिष्टशब्दात् अण् प्रत्ययः भवति, अण् प्रत्ययः भवति चेत् पैष्ट इति भवति। अनन्तरं पुनः टिठाणञ् इति सूत्रेण ङीपु प्रत्यये पैष्टी सुरा इति प्रयोगः भवति, पैष्टी सुरा। तत्र किं नास्ति, पिष्टस्य विकारः इत्यर्थे नास्ति पैष्टी, पिष्टस्य इदम् इत्यर्थे तत्र तस्य इदम् इति सूत्रेण अण् प्रत्ययः भवति, तत्र पैष्ट इति भवति, अण् प्रत्ययः भवति चेत् तदनन्तरं पुनः सुरा इति स्त्रीलिङ्गशब्दः, तेन कारणेन पैष्टी सुरा इति तत्र विवरणमस्ति। सामान्यविवक्षायां तस्य इदम् इति अण्, तदेव तत्र आचार्यः विवरणं कृतवान्। सामान्य सम्बन्धसामान्यविवक्षायाम् इत्यर्थः। सामान्यविवक्षायाम् इत्युक्ते सम्बन्धसामान्यविवक्षायां तस्य इदम् इति अण् प्रत्ययः भवति, तत्र तेन पैष्टी इति भवति, रैट्। संज्ञायां कन्, यदि सप्ज्ञार्थकः भवति पिष्टादिति अनुवर्तते,
पिष्टाद् संज्ञायां कन् प्रत्ययः भवति इत्यर्थः। पिष्टाद् किं भवति? पिष्टाद् षष्ठीसमर्थपिष्टशब्दाद् संज्ञा विषये विकारार्थे अभिधेये कन् इति भवति। यदा वयं पूर्वम् उक्तवन्तः पिष्टकं, सुपिष्टकं, पिष्टकम् इति शब्दः कन् प्रत्ययान्तः शब्दः। कन् प्रत्ययान्तः शब्दः। एकनिमेषः। हरि ओम्। आम्, तर्हि अत्र एवमस्ति, तत्र पिष्टशब्दादिति पिष्टादित्यर्थः। तत्र मनोरमायां किमपि अस्ति वा इति पश्यामः। पश्यतु, संज्ञायां कन् विकारविशेष इति। यदा पिष्टकम् इत्युक्ते अपूप इत्यर्थः। अपूपः, अपूपः इति। अपूपः इति अहं पश्यामि इदानीम् अत्र पूपः अपूपः पिष्टकः स्यादिति अत्र अत्र सिद्ध अत्र अस्माकं कौमुद्यामपि दत्तमस्ति। पश्यतु, पूपः अपूपः पिष्टकः स्यात् इति अमरकोशः। तर्हि अमरसिंहस्य कालखण्डेपि बिस्कट् आसीत् इति मन्ये। पिष्टकः इति दृश्यते अत्र। अपूपः इति बैक्ड् तथा किमपि भवति तदा तस्मिन् कालस्य। इदानीं वयम् अपूपः इति पूपः अपूपः इत्यादिकं वयं जानीमः। यदा अप्पे इत्यादिकं भवति खलु, तस्य कृते अपूपः इति शब्दस्य प्रयोगः क्रियते। अत्र भवतः अप्पे इति निर्माणं कुर्वन्ति, तद् अस्माकं केरळेषु अपि अपूपः इति किञ्चित् भिन्नं भवति। एकं दोसा इव निर्माणं करोति, तत्सर्वम् अपूपः इत्युच्यते। परन्तु तत्र अमरकोशे तु पश्यतु, पूपः अपूपः पिष्टकः इति अमरकोशे अस्ति। तर्हि अमरसिंहस्य काले अपि अप्पे आसीत्, पिष्टकमपि आसीत्, बिस्कट् अपि आसीत्। अग्रे गच्छामः। व्रीहेः पुरोडाशे इति। व्रीहेः पुरोडाशे इति। अप्पे इति मम बहु प्रियमस्ति, तेन कारणेन मम आनन्दः जातः। अस्माकं केरळेषु अपूपः नाम तत्रापि एवम् एक मध्यभागे किञ्चित् बृहदाकारः जडः भवति, सैड् मध्ये हल्का भवति, दोसा इव एकं निर्माणं करोति, एक तवा मध्ये स्थापयित्वा तदेक किञ्चित् जाड् भवति। तद् वस्तुतः अपूपः इति वयं केरळेषु व्यवहरामः। तत्र अस्माकं प्रियं खाद्यमस्ति तत्। एनिवे, इदानीं पौष्टिकं तु अस्ति एव। वयं पौष्टिकमस्ति। केरळेषु यत्किमपि तत्र खाद्यं भवति, तद् अल्पाहारः भवति, प्रातःकालस्य ब्रेक्फास्ट् इति, तत्सर्वं पौष्टिकमस्ति। तत्र कदापि तैलयुक्तं वा तत्किमपि न भवति। यदा दोसा वा भवतु, इड्ली वा भवतु, तत्र कुत्रापि तैलस्य विनियोगः बहु न्यूनः। फ्रैड् ऐटम्स् तथा न भवति इति एकवैशिष्ट्यम् एकैकराज्यस्य। एनिवे, तत् स्मरणम् आगतं प्रातःकाले, परन्तु इदानीम् अपूपं तु न प्राप्नोति, केवलं स्मरणमेव भवति। व्रीहेः पुरोडाशे इति अग्रिमं सूत्रम्। व्रीहेः पुरोडाशे इति अग्रिमं सूत्रम्। तत्र मयट् प्रत्ययः भवति। मयट् प्रत्ययः अत्रापि अनुवर्तते। व्रीहेः पुरोडाशे इति मयट् प्रत्ययः अनुवर्तते। तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकादित्यादिकम् अत्रापि भवति। पुरोडाशः नाम किं भवति? तत्र पुरोडाशस्तु न पिष्टकः। तद् किं भवति? तद् किम् अथुङ्गमनपूपाकृतिम् अश्वभमात्रं पुरोडाशं करोति इति श्रुतेः इति अस्ति। यज्ञविशेषः, यज्ञस्य हविर्विशेषः अस्ति पुरोडाशः। पुष्टकः नास्ति। पुष्टकः नास्ति इत्यर्थः। तत्र एतद् उपयुज्य करोति, किं वदति, व्रीहि उपयुज्य एव करोति। व्रीहि नाम अत्र धान्यं, तण्डुलम् इत्यर्थः व्रीहि इति। अथवा भिन्न तादृशधान्यम् उपयुज्य करोति। पुरोडाशात्मके विकारे नित्यं मयट् स्यात् इत्यर्थः। मनोरमा पुरोडाशके, तत्र पुरोडाशात्मके विकारे नित्यं मयट् स्यात् इति। तदेव देखिए, पश्यतु, पुरोडाशात्मके विकारे नित्यं मयट् स्यात्।
तत्र नित्यं मयट् स्यात् इति किं भवति व्रीहिमयः पुरोडाशः पुरोडाशः अपि अपूप इव किञ्चित् निर्माणं करोति यज्ञस्य कृते अपूप इव भवति तदपि परन्तु तद् यज्ञे हविर्रूपेण स्थापयितुं निर्माणं करोति व्रीहि उपयुज्य करोति व्रीहि उपयुज्य करोति अरे तत्र मीमांसा शास्त्रे किं भवति तस्य व्रीहेः तुषा निवारणेपि तत्र एवं व्यवस्थाः भवन्ति तदर्थमपि अस्ति तुषा तुषा इत्युक्ते तूस् यदा यदा तस्य बहिः धान्यानाम् एकम् आवरणं भवति खलु तस्य नाम तुषा इति उच्यते तुषा इति संस्कृते वदति तुषा तुषा निष्कासनम् इत्युक्ते तस्य यदा यदा कृषिक्षेत्राद् वयं धान्यम् आनयामः तस्य पुरतः एकम् आवरणं भवति तदा आवरणं तुषा यदा वयं तद् मिल् मध्ये यत्र कुत्रापि गत्वा तद् निष्कासयामः परन्तु यज्ञेषु तथा नियमः अस्ति तत् कथं निष्कासनीयम् इति मुसले स्थापयित्वा तत् सर्वं कुर्वन्ति अस्तु मीमांसा विषयं यदा पठन्ति तदा अवगन्तुं शक्नुमः अस्तु तर्हि पुरोडाशात्मके विकारे नित्यं मयट् स्यात् इत्यर्थः तर्हि किं भवति व्रीहिमयः पुरोडाशः तर्हि अपरः प्रश्नः तत्र अस्ति तत्र व्राह्यम् इति कथं रूपं भवति इति एकः प्रश्नः तत्र व्रीहिमयः पुरोडाशः इति भवन्तः उक्तवन्तः परन्तु एवमपि श्रूयते व्राह्यम् इति तदस्मिन् अर्थे अस्ति वा भवन्तः अत्र वदन्ति नित्यं मयट् इति उक्तं नित्यं मयट् इत्युक्ते पुनः व्राह्यम् इति कथं रूपं भवति वैकल्पिकम् इति प्रश्नः तर्हि उक्तम् आचार्येण व्राह्यम् अन्यत् व्राह्यम् इति एतस्मिन् अर्थे नास्ति व्राह्यम् इति पुरोडाशार्थे नास्ति व्राह्यम् अन्यत् व्राह्यं नाम तत्र व्रीहिशब्दात् अण् प्रत्ययान्तः शब्दः तस्य इदम् इत्यर्थे व्रीहिशब्दात् अण् प्रत्ययान्तः तस्य इदम् इत्यर्थे भवति पुरोडाश इत्यर्थे नास्ति पुरोडाश इत्यर्थे व्रीहिमय इत्येव प्रयोगः भवति तत्र नित्यं मयट् प्रत्ययः भवति इत्यर्थः व्रीहेः पुरोडाशः इति असप्ज्ञायां तिलयवाभ्याम् इति अग्रिमं सूत्रम् असप्ज्ञायां तिलयवाभ्याम् इति तिलशब्दात् यवशब्दात् च किं भवति असप्ज्ञायां यथा सप्ज्ञार्थे इतरार्थे सप्ज्ञार्थः यत्र नास्ति तत्र तिलशब्दात् यवशब्दात् भक्ष्यपदार्थः तिलशब्दः तथा यवशब्दः भक्ष्यपदार्थः तत्र वस्तुतः मयट् प्राप्तं न भवति कारणं तत्र एक व्यावृत्तिः अस्ति अभक्ष्य आच्छादनयोः इति वयं पठितवन्तः पूर्वम् अभक्ष्य आच्छादनयोः इति मयट् प्रत्ययः भक्ष्यवाचकशब्देभ्यः पुनः किम् आच्छादनवाचकशब्देभ्यः न भवति इति अस्माभिः पूर्वं पठितं तर्हि तत्र तस्य अपवादरूपेण एतदस्ति तिलशब्दः यवशब्दः एतेभ्यः सप्ज्ञेतरे अर्थे सप्ज्ञार्थः यत्र न भवति सप्ज्ञा भिन्नवाची अर्थे किं भवति तत्र मयट् प्रत्ययः भवति तिलशब्दात् यवशब्दात् तिलस्य विकारः अवयवः वा तिल प्लस् मयट् तिलमयं सुप्रत्ययमादेशे तिलमयं यवं ज्वारि यवमयम् इति भवति यत्र सप्ज्ञार्थः भवति तत्र मयट् न भवति तत्र पश्यतु तिलस्य किं भवति तिलात् जातम् इत्यर्थे तत्र नाम अस्ति संज्ञा अस्ति तैलम् इति इदानीं संज्ञा अस्ति तेन कारणेन तेल् इति भवन्तः इंग्लिश् मराठी भाषायां वदन्ति तेल् इति तिलात् जातम् इत्यर्थे तैलम् इति शब्दस्य अस्ति तैलशब्दात् आगतः शब्दः अस्ति तेल् इति परन्तु इदानीं भवन्तः तेल् इति शब्दः संज्ञा इत्येव उपयुज्यते न तत्र तस्य यौगिकार्थः कुत्र अस्ति तेल् इति इदानीं रूढी अस्ति नाम संज्ञा तेन कारणेन भवन्तः फल्ली तेल् तिल्ली तेल् इत्यादिकं भिन्न तिल्लीका तेल् इति किमर्थं तिल्लीका तेल् इति विशेषतया वक्तव्यं तद् वस्तुतः तैलम् इत्युक्ते तिल्ली तैलमेव अस्ति खलु
तिलात् जातम् इति तैलम् अस्ति, तो फिर आप क्यों भवन्तः किमर्थं भिन्नं तिल्ली का तेल क्यों बोलना है? तैलम् इत्युक्ते तिलात् जातं तैलं तेल, परन्तु तैलम् इति इदानीं तस्मिन् अर्थे नास्ति, स नामशब्दः जातः, नामरूपम् अभूत् इदानीं। तेन कारणेन भवन्तः वदति कोब्रा तेल, अहं प्रथमं महाराष्ट्रम् आगतवान्, अहं न जानामि स्म, जनाः वदन्ति स्म कोब्रा तेल इति। अहं पृष्टवान् कोब्रा इति मम बाल्यकाले अहम् इंग्लिश् भाषायां कोब्रा इति पठितवान् अस्ति। कोब्रा इत्युक्ते महान् सर्पः, कोब्रा कोब्रा तेल इति बाद में कोब्रा इति वदति। ओ कोब्रा इति वस्तुतः एकम् अन्तिमं उक्त्वा अद्यतनवर्गम् अत्र समापयामि। स शब्दः कुतः जातः इति भवन्तः जानन्ति वा? कोब्रा इति कोऽपि वक्तुं शक्नोति? तस्य शब्दस्य मूलनिष्पत्तिः कुतः इति? कोब्रा इति शब्दः वस्तुतः कोब्रा इत्युक्ते नालिकेरं तद् द्विधा कर्तनं कृत्वा तद् विभज्य शुष्कयति, शुष्कनारिकेलं करोति, शुष्कयति, तदनन्तरं तस्य अन्तः यद् भवति तद् निष्कासयति, कुत्र? नारिकेलात् तद् निष्कासयति, तत्र अन्तः यः भागः भवति तं निष्कासयति। तद् मलयाळभाषायां कोप्रा इति शब्दः, तस्य मूलशब्दः, तस्य शब्दः अस्ति कोप्रा, KOPRA, कोप्रा इति मूलशब्दः। तद् केनापि प्रकारेण ततः तैलं निष्कासयति, कारणं नालिकेरं विभज्य शुष्कीकृत्य तस्य अन्तः यः भागः भवति तत्र पल्प् इति भवति, तद् निष्कास्य शुष्कं भवति, तत् शुष्कपल्प् अस्ति, तस्य नाम मलयाळभाषायां कोप्रा इति वदति। कोप्रा इति मलयाळशब्दः। तद् केरळतः 2000 किलोमीटर प्रवासं कृत्वा स शब्दः महाराष्ट्रं प्राप्तः। तदा कोप्रा पकारः बगारः जातः, ककारः खकारः जातः, तर्हि कोब्रा इति वदन्ति अत्र। वस्तुतः मूलशब्दः कोप्रा, ततः यत् तैलं निष्कासयति तत् कोप्रा तैलम् इति वयं न वदामः, नारियल् तैलम् इति वदामः, नालिकेर तैलम् इति। परन्तु तैलम् इति संज्ञा जाता इति मम कथनस्य आशयः। एतद् लिङ्ग्विस्टिकली एतस्य किं वदति इत्युक्ते स्पेशलैसेशन् आफ् दि मीनिङ्ग्, जनरलैसेशन् आफ् दि मीनिङ्ग् इति। वस्तुतः एकस्य अर्थस्य सामान्यकरणम् इति। वस्तुतः स्पेशल अर्थः तैलम् इति, तिलात् जातम् इति, तस्य सामान्यकरणम् इति तैलम् इति नामकरणम् इति शम्।